ओम नमः शिवाय। ओम महाकालाय नमः। आज आप शक्तिशाली महाकाल कवच श्रवण करने जा रहे हैं। ये कवच हमने पूर्ण 5 बार श्रवण करने के लिए उपलब्ध कराया है। इस कवच को श्रवण करने मात्र से सभी प्रकार के संकट, विघ्न, विपत्ति, रोग, दोष समाप्त हो जाते हैं। प्रेत, भूत, तंत्र, परविद्या एवं नकारात्मक ऊर्जा का नाश होता है। सभी तरह के शत्रु खत्म हो जाते हैं। चलिए इस दिव्य कवच को श्रवण करते हैं। महाकाल भगवान से प्रार्थना करते हैं कि हमारी हर तरह की व्याधि से रक्षा करें। सुनते रहिए दिव्य शक्तिशाली कवच। श्री गणेशाय नमः। ओम अथ वक्ष्यामि देवेशी कवचम मंत्र गर्भकम मूल मंत्र स्वरूपं च विश्वमंगलकाभिधं सर्व संपत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूल विद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टोपछन्द इत्युक्तं महाकालाश्च देवता ऊर्जबीजं पराशक्ति तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णमहाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रय विभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्त्रं भैरवं तु सदा स्मरेत एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रं कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्देन सौ मम ह्रीङ्कारं हृदयं पातु हं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अभ्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके ऊर्जयुगमं पातु पादौ स्वाहा पादतलं मम षोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमेभ्यः दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहारभैरवः दिगम्बरः शंसानस्थः पातु दिक्षु विदिक्षु च ॐ शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शस्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं
ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेशयैव चापरः रूपेण स्मरतुल्येष्टो कामनीनां प्रियो भवेत् तस्माद्देतत् कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्धरम स्वयंभू कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुर्यात्यपरमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्था सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं सुनिव्यति श्रीरुद्रयामले तन्त्रे विश्वमङ्गलना महाकालकवचं सम्पूर्णम् श्रीगणेशाय नमः ॐ अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टोप्छन्द इत्युक्तं महाकालाश्च देवता ऊर्जबीजं पराशक्ति तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णमहाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रय विभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं ओमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रं कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्देन सौ मम ह्रीङ्कारं हृदयं पातु हं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यान
लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके ऊर्जयुगमं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेभ्यः दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहारभैरवः दिगम्बरः संसानस्थः पातु दिक्षु विदिक्षु च ॐ शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शस्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेशैव चापरः रूपेण स्मरतुल्येष्टो कामनीनां प्रियो भवेत् तस्माद्देतत् कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो पश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्धरम स्वयंभू कुसुमस्रजाः कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुर्यात्यपरमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाभिषेत् यस्य कण्ठगतं तस्य करस्था सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं इति श्रीरुद्रयामले तन्त्रे विश्वमङ्गलना महाकालकवचं सम्पूर्णम् श्रीगणेशाय नमः ॐ अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टोप्छन्द इत्युक्तं महाकालाश्च देवता ऊर्जबीजं पराशक्ति तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णमहाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयं
वस्त्रत्रय विभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्त्रं भैरवं तु सदा स्मरेत एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रं कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्दे नशौ मम ह्रीङ्कारं हृदयं पातु हं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अभ्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके ऊर्जयुगमं पातु पादौ स्वाहा पादतलं मम ह्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमेभ्यः दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहारभैरवः दिगम्बरः शंसानस्थः पातु दिक्षु विदिक्षु च ॐ शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शस्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेशयैव चापरः रूपेण स्मरतुल्येष्टो कामनीनां प्रियो भवेत् तस्माद्देतत् कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो पश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्धरम स्वयंभू कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुर्यात्यपरमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाभिषेत् यस्य कण्ठगतं तस्य करस्था सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं इति श्रीरुद्रयामले तन्त्रे विश्वमङ्गलना महाकालकवचं सम्पूर्णम् श्रीगणेशाय नमः ॐ अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्
वरप्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टोपछन्द इत्युक्तं महाकालाश्च देवता ऊर्जबीजं पराशक्ति तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णमहाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रय विभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं भैरवं तु सदा स्मरेत एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रं कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्देन सौ मम ह्रीङ्कारं हृदयं पातु हं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अभ्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके ऊर्जयुगमं पातु पादौ स्वाहा पादतलं मम ह्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमेभ्यः दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहारभैरवः दिगम्बरः शंसानस्थः पातु दिक्षु विदिक्षु च ॐ शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शस्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेशयैव चापरः रूपेण स्मरतुल्येष्टो कामनीनां प्रियो भवेत् तस्माद्देतत् कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं
प्रभौ भूर्जे लिखेद्धरम स्वयंभू कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुर्यात्य परमां गतिम् धनकामो लभेद्वित्तम् पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाभिषेत् यस्य कण्ठगतं तस्य करस्था सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं सुनिव्य इति श्रीरुद्रयामले तन्त्रे विश्वमङ्गलना महाकालकवचं सम्पूर्णम्। श्रीगणेशाय नमः। ॐ अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टोपछन्द इत्युक्तं महाकालाश्च देवता ऊर्जबीजं पराशक्ति तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णमहाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रय विभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं भैरवं तु सदा स्मरेत एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रं कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्देनसौ मम ह्रीङ्कारं हृदयं पातु हं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अभ्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके ऊर्जयुगमं पातु पादौ स्वाहा पादतलं मम ह्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमेभ्यः दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्य
नीच्यामूर्धगः पातु पूर्वे संहार भैरवः दिगंबरः संसानस्थः पातु दिक्षु विदिक्षु च ॐ शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शस्त्रज्ञानमाप्नोति सुचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेशयैव चापरः रूपेण स्मरतुल्येष्टो कामनीनां प्रियो भवेत् तस्माद्देतत् कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्धरम स्वयंभू कुसुमस्रजाः कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुर्यात्यपरमां गतिं धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्था सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं इति श्रीरुद्रयामले तन्त्रे विश्वमङ्गलनाम महाकालकवचं सम्पूर्णम्।